इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः नरेन्द्रदत्त सेमवालः। आदौ मुख्यवार्ताः। सर्वोच्च न्यायालयेन कोलकाता चिकित्सालये एकस्याः महिला चिकित्सिकायाः दुष्कर्म हत्या प्रकरणे स्वास्थ्यकर्मिणां सुरक्षायै राष्ट्रिय कार्यबलस्य निर्माणं कृतमस्ति। भारत मलेशियाभ्यां पारस्परिक सहयोग क्षेत्रेषु अनेकानि सन्धिपत्राणि हस्ताक्षरितानि। संघलोक सेवा आयोगः पार्श्वप्रवेशं प्रति पुनर्निर्दिष्टं विज्ञापनं निरसितवान्। जम्मूकश्मीर प्रदेशे विधानसभा निर्वाचनस्य प्रथमस्य चरणस्य नामाङ्कन प्रक्रिया अद्य समारब्धा। अपि च भारतीय ऋतुविज्ञान विभागेन आगामि दिवसद्वयोः पूर्वोत्तरक्षेत्रेषु प्रचण्डवृष्टेः सम्भावना व्यक्तीकृता अस्ति। अथ वार्ताः विस्तरेण। सर्वोच्च न्यायालयेन स्वास्थ्यकर्मिणां सुरक्षायै राष्ट्रिय कार्यबलस्य निर्माणं कृतमस्ति। मुख्य न्यायाधीशः DY चन्द्रचूडस्य नेतृत्वे पीठेन कोलकाता चिकित्सालये एकस्याः महिला चिकित्सिकायाः दुष्कर्म हत्या प्रकरणस्य श्रवणकाले कार्यबलाय सप्ताहत्रयानन्तरं स्वस्य अन्तरिम प्रतिवेदनं मासद्वयानन्तरं च अन्तिम प्रतिवेदनं समर्पयितुं निर्देशः प्रदत्तः अस्ति। मुख्य न्यायाधीशः अवदत् यत् न्यायालयः महिलानां सुरक्षां सुनिश्चेतुं देश-विदेशात् आगतानां वैद्यानां सुरक्षायै राष्ट्रिय कार्यबलस्य स्थापनां करोति। एतत् कार्यबलं दिङ्निर्देशान् अनुशंसयिष्यति, ये सम्पूर्णे देशे प्रवर्तयिष्यन्ते। सम्पूर्णे देशे वैद्यानां स्वास्थ्यकर्मिणां च असुरक्षितकार्यपरिस्थितेः विषये चिन्तां प्रकटयन् न्यायालयः अवदत् यत् विद्यमान विधिः वैद्यानां संस्थागत सुरक्षां पर्याप्ततया न व्यक्तीकरोति। न्यायालयः अवदत् यत् तेन वर्गीकृत विषयेषु अवधानं प्राप्तुं कोलकाता नगरस्य RG कर चिकित्सालये चिकित्सिकायाः दुष्कर्मस्य हत्याया च विषये स्वप्रेरणया अवधानं स्वीकृतम् अस्ति। न्यायालयः अवदत् यत् व्यावहारिक धरायां परिवर्तनार्थं देशः अन्यस्य दुष्कर्मस्य हत्यायाः च प्रतीक्षां कर्तुं न शक्नोति। भारत मलेशियाभ्यां श्रम आजीविका क्षेत्रे आयुर्वेद पारंपरिक चिकित्सा विधि क्षेत्रयोः डिजिटल तंत्रज्ञान संस्कृति पर्यटन युवा क्रीडा सहयोग क्षेत्रेषु च अनेकानि सन्धिपत्राणि हस्ताक्षरितानि। द्वावेव देशौ लोकप्रशासनस्य शासन संशोधनस्य परस्पर सहयोगस्य क्षेत्रे चापि सन्धिपत्रेषु हस्ताक्षराणि कृतवन्तौ। नवदिल्ल्यां प्रधानमन्त्रिणा नरेन्द्रमोदिना मलेशिया देशस्य समकक्षीयेन दातो सेरी अनवर बिन इब्राहिम इत्यनेन सह प्रतिनिधिस्तरीय वार्तायाः अनन्तरम् एतेषु सन्धिपत्रेषु हस्ताक्षराणि कृतानि। संयुक्त पत्रकार सम्मेलनं सम्बोधयता प्रधानमन्त्रिणा नरेन्द्रमोदिना प्रोक्तं यत् भारत मलेशिया देशौ समग्र सामरिक सहभागित्वं वर्धयितुं निर्णयं कृतवन्तौ। श्रीमोदीवर्यः अवदत् यत् द्वयोः देशयोः मध्ये रणनीतिक सहभागित्वं 10 वर्षाणि पूरयिष्यति। विगत वर्षद्वयोः अस्यां सहभागितायां नूतनः वेगः समागतः अस्ति। सः अवदत् यत् प्रतिनिधिस्तरीयायां वार्तायाम् उभयपक्षौ परस्पर सहयोगस्य सर्वेषु क्षेत्रेषु विस्तृत चर्चां कृतवन्तौ। भारत मलेशिया देशयोः मध्ये आर्थिक सहयोगस्य प्रचुर सम्भावनाः सन्ति, श्रीमोदी इति कथितवान्। फिनटेक, सेमीकंडक्टर्स, रक्षा उद्योग, कृत्रिम बुद्धि, क्वांटम तंत्रज्ञानम इत्यादिषु नूतन क्षेत्रेषु सहभागं वर्धयितुम् आवश्यकता अस्ति इति अपि प्रधानमन्त्री अवोचत्। सः अवदत् यत् भारतस्य UPI इत्येतत् मलेशिया देशस्य पेनेट इत्यनेन सह योजयितुम् उभयपक्षौ अपि कार्यं करिष्यतः। अस्मिन् अवसरे मलेशिया देशस्य प्रधानमन्त्री दातो सेरी अनवर बिन इब्राहिम अवदत् यत् बहूनि क्षेत्राणि सन्ति यत्र उभयपक्षाभ्यां समधिकम् अन्वेषणं कर्तव्यमस्ति। सः अवदत् यत् भारतं समृद्धेतिहास संस्कृति सभ्यता समन्वितं महत् राष्ट्रमस्ति। संघलोक सेवा आयोगः पार्श्वप्रवेशं प्रति पुनर्निर्दिष्टं विज्ञापनं निरसितवान्। सूचना प्रसारण मन्त्री अश्विनी वैष्णवः अकथयत् यत् आरक्षणस्य सिद्धान्तैः सह पार्श्वप्रवेशस्य संरेखनस्य निर्णयः
प्रधानमन्त्री नरेन्द्र मोदी वर्यस्य सामाजिक न्यायं प्रति प्रतिबद्धतां दर्शयति इति। पूर्वं सर्वकारेण यूपीएससी इत्यायोगः प्राशासनिक सेवायां पार्श्वप्रवेश सम्बद्धं विज्ञापनं निरसितुम् आदिष्टः आसीत्। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। जम्मू कश्मीर प्रदेशे भारतस्य निर्वाचन आयोगेन प्रख्यापितायाः अधिसूचनायाः अनन्तरम् अद्य विधानसभा निर्वाचनस्य प्रथमस्य चरणस्य नामाङ्कन प्रक्रिया समारब्धा। पुलवामा, अनन्तनाग, शोपियां, कुलगाम, रामबन, किश्तवाड़, डोडा इत्येतेषु मण्डलेषु 24 विधानसभा निर्वाचनेषु प्रथमचरणे मतदानं सितम्बर मासस्य 18 दिनाङ्के भविष्यति। अधिसूचनायाः अनुगुणम् अभ्यर्थिनः एतेभ्यः निर्वाचनासनेभ्यः अगस्त मासस्य 27 दिनाङ्कपर्यन्तं नामाङ्कनं कर्तुं शक्नुवन्ति। उपभोक्तृकार्यस्य, खाद्यस्य, सार्वजनिक वितरण विभागस्य च निदेशकेन प्रह्लाद जोशी इत्यनेन अद्य नवदिल्ल्यां 60 प्रतिमूल्य आपणान् जनपोषण केन्द्रेषु परिवर्तयितुं प्रायोगिक कार्यक्रमस्य आरम्भः कृतः आसीत्। जनसम्मेलनं सम्बोधयन् श्री जोशीवर्यः अवदत् यत् जनपोषण केन्द्राणि उचितमूल्य आपण विक्रेतृभ्यः स्वस्य आयं वर्धयितुं साहाय्यं करिष्यन्ति इति। मन्त्री अन्यान् 5 कार्यक्रमान् अपि उद्घाटितवान्। मेरा राशन ऐप, गुणवत्ता प्रबंधन प्रणाली, गुणवत्ता हस्त पुस्तिका, भारतीय खाद्य निगमस्य अनुबंध पुस्तिका, प्रयोगशालानां प्रत्यायनम् इत्येत्यादीन् समेत्य अन्य कार्यक्रमाणाम् अपि शुभारम्भं सः विहितवान्। परिवर्तितानि जनपोषण केन्द्राणि मिलेट इति महान्नानि द्विदलधान्यानि, खाद्यतैलम् इत्यादयः पोषणसामग्र्यः प्रतिस्पर्धात्मक मूल्येषु प्रदास्यन्ति। पूर्वम् उचित मूल्य आपणेषु केवलं गोधूमाः, तण्डुलाश्च उपलभ्यन्ते स्म। एतानि केन्द्राणि उचित मूल्य आपण विक्रेतृभ्यः अतिरिक्त राजस्वं प्रदास्यन्ति। जनपोषण केन्द्रस्य उपक्रमः इंडिया एट 2047 इति सभी को अनाज पोषित समाज इति संकल्पेन सह सम्बद्धः अस्ति, येन प्रत्येकं नागरिकः पर्याप्तं पौष्टिकं च भोजनं प्राप्नुयात् इति सुनिश्चितं भवेत्। प्रधानमन्त्रिणा नरेन्द्र मोदिना पूर्व प्रधानमन्त्रिणे राजीव गान्धिने श्रद्धाञ्जलिः समर्पितः। अवधेयं यत् अद्य राजीव गान्धिवर्यस्य जन्मजयन्ती अस्ति। लोकसभायां विपक्षस्य नेता कांग्रेस दलस्य च सांसदः राहुल गान्धी पूर्व प्रधानमन्त्रिणे राजीव गान्धिने पुष्पाञ्जलिं समर्पयितुं नवदिल्लीस्थं वीरभूमिम् अगच्छत्। कोलकाता नगरे एकस्याः चिकित्सिकायाः कथित दुष्कर्म हत्या प्रकरणम् अधिकृत्य टीएमसी सर्वकारस्य उपरि भाजपादलेन अद्य प्रहारः कृतः। नवदिल्ल्यां प्रसारमाध्यमान् सम्बोधयन् भाजपादलस्य प्रवक्ता डॉ सुधांशु त्रिवेदी आरोपान् प्रख्यापितवान् यत् अस्मिन् प्रकरणे साक्ष्यान् भिन्न विधिभिः विनाशयितुं प्रयत्नाः विहिताः सन्ति। सः अवदत् यत् घटनायाः विषये टीएससी सर्वकारं विरुध्य सर्वोच्च न्यायालयेन उत्थापिताः प्रश्नाः गम्भीराः सन्ति। भारतीय ऋतुविज्ञान विभागेन आगामी दिवसद्वयोः पूर्वोत्तरक्षेत्रेषु प्रचण्डवृष्टेः सम्भावना व्यक्तीकृता अस्ति। ऋतुविज्ञान विभागस्य अनुसारं देशस्य मध्यभागेषु पश्चिमविक्षोभस्य कारणात् मध्यमतः प्रबलपर्यन्तं वृष्टिपातं समभवत्। आरके जेनामणि इत्येषः आकाशवाणीं संसूचितवान् यत् उत्तरप्रदेशस्य उपरि सैडोनिक आर्कुलेशन इत्यस्य कारणात् विभागेन पंजाब, हरियाणा, उत्तराखण्ड, हिमाचल प्रदेशेषु श्वः यावत् प्रचण्डवृष्टेः संचेतना प्रदत्ता अस्ति। इति वार्ताः।